कृष्णा स्वयं समभवत् परमकुमानियो गोविंदमाधिपुरुषम् यस्य प्रभा प्रभवतो जगदंडकोटि कोटि स्वसेवसुतादि विभूति गुणम् तद्ब्रह्म निष्कलम् अनंतम् अशेषभूतम् गोविंदमाधिपुरुषम् मायादियस्य जगदंड सतानि सूते त्रैगुण्य तद् विषय वेग विताय माना सत्वावलंबि पर सत्व विशुद्ध सत्वम् गोविंदमाधिपुरुषम् आनंद चिन्मय रसात्मतया मनसु यः प्राणिनां प्रतिफलं स्मरतां उपेक्ष्य लीलायितेन भुवनानि जयत्रजस्वम् गोविंदमाधिपुरुषम् गोलोकनामि निजधामि तले च तस्य देवी महेशु हरिधामि सुते सुतेषु ते प्रभावनिचया विकाशयेन गोविंदमाधिपुरुषम् तमहं भजामि।